ओम श्री परमात्मने नमः। गीताभ्यासे 11-49 मा ते व्यथा मा च विमूढ़ भावो। मा ते व्यथा मा च विमूढ़ भावो। मा ते व्यथा मा च विमूढ़ भावः। दृष्ट्वा रूपं घोरमीदृं ममेदम्। दृष्ट्वा रूपं घोरम् ईदृक् मम इदम्। व्यपेतभिः प्रीतमनाः पुनस्त्वं। व्यपेतभिः प्रीतमनाः पुनः त्वं। तदेव मे रूपमिदं प्रपश्य। तत् एव मे रूपम् इदं प्रपश्य। वाक्यांशः विश्लेषणम्। I have columns here. अनुक्रमाङ्कः, कर्तृपदीयाः, कर्मपदीयाः, अन्ये सुबन्ताः, विधेयाः, अव्ययानि, कृदन्ताः, तिङन्ताः। इदम् ईदृक् घोरं रूपं मम दृष्ट्वा। व्यथा ते मा अस्तु। विमूढभावः च मा अस्तु। व्यपेतभिः प्रीतमनाः त्वं। तत् एव इदं रूपं मे पुनः प्रपश्य. एव is actually an avyayam but fits in better here. अन्वयशः शब्दाभ्यास। मम इदम् ईदृक् घोरं रूपं दृष्ट्वा। मम अस्मत् सर्वनाम षष्ठी एकवचनम्। इदं सर्वनाम अत्र नपुंसकलिङ्गं द्वितीया एकवचनम्। ईदृक् ईदृश like this विशेषणम् अत्र नपुंसकलिङ्गं द्वितीया एकवचनम्। घोरं घोर फियर्स विशेषणम् अत्र नपुंसकलिङ्गं द्वितीया एकवचनम्। रूपं रूप फॉर्म काउंटेनेंस नपुंसकलिङ्गं द्वितीया एकवचनम्। दृष्ट्वा दृश् धातोः क्त्वान्तं। दृश् दृशिर् प्रेक्षणे टू सी टू लुक। भ्वादिः प्रथमगणीयः परस्मैपदी सकर्मकः अनिट्। ते व्यथा मा अस्तु। ते युष्मत् सर्वनाम षष्ठी एकवचनम्। व्यथा डिस्ट्रेस स्त्रीलिंगं प्रथमा एकवचनम्। मा नो नॉट अव्ययम्। अस्तु अस् धातोः लोटि प्रथमपुरुषः एकवचनम् करेक्ट। अस् असंग भुवि टू बी टू एग्जिस्ट अदादिः द्वितीयगणीयः परस्मैपदी अकर्मकः सेट। विमूढभावः च मा अस्तु। विमूढभावः विमूढभाव पुल्लिङ्गं प्रथमा एकवचनम्। विमूढस्य भावः विमूढभावः षष्ठी तत्पुरुषः। विमूढस्य विमुह धातोः क्तविशेषणं विमूढ कन्फ्यूज्ड परप्लेक्स्ड। अत्र पुल्लिङ्गं षष्ठी एकवचनम्। भावः डिस्पोजिशन पुल्लिङ्गं प्रथमा एकवचनम्। च एंड अव्ययम्। व्यपेतभिः प्रीतमनाः त्वं। तत् एव मे इदं रूपं पुनः प्रपश्य। व्यपेतभिः व्यपेतभि विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनम्। व्यपेताभिः यस्मात् सह व्यपेतभिः बहुव्रीहि। Incidentally, this vyapetabhihi is a rare example of dirgha ikara, but pullingam. Normally, dirgha ikara, nadi, stri, lakshmi, they are all strilingi. But here vyapetabhihi is pullingam. Vyapeta, vyape, vi plus apa plus i धातोः क्तविशेषणं व्यपेत गॉन अवे। अत्र स्त्रीलिंगं प्रथमा एकवचनम्। भीः फियर स्त्रीलिंगं प्रथमा एकवचनम्। प्रीतमनाः प्रीतमनस् विशेषणम् अत्र पुल्लिंगं प्रथमा एकवचनम्। प्रीतं मनः यस्य सः प्रीतमनाः बहुव्रीहि। प्रीतं प्री धातोः क्तविशेषणं प्रीत। प्री प्रीं प्रीतौ to please, to love, to show affection. दिवादिः चतुर्थगणीयः आत्मनेपदी।
सकर्मकः अनिट्. Also pre, प्रीं, प्रीं, प्रीं. तर्पणे कान्तौ च. To love, to satisfy, to wish, to desire, to show kindness. See, preen, ng makes indicates that the dhatu is atmanepadi, and nya indicates that the dhatu is ubhaypadi. Pri, preen, tarpane, kantaucha, kriyadihi, navamganiya ubhaypadi. Sakarmakaha, anit. Manaha, manas, mind, नपुंसकलिंगम प्रथमा एकवचनम. त्वम युष्मत् सर्वनाम प्रथमा एकवचनम. तत् सर्वनाम अत्र नपुंसकलिंगम द्वितीया एकवचनम. एव ओन्ली अव्ययम. मे अस्मत् सर्वनाम अत्र षष्ठी एकवचनम. पुनः अगेन अव्ययम. प्रपश्य प्रदृश धातोः लोटि मध्यम पुरुषः एकवचनम. प्रदृश प्रथमगणीयः परस्मैपदी. टू सी, बिहोल्ड, टू लुक एट. अन्वयार्थः, ओवरऑल मीनिंग. मम इदम ईदृक् घोरम रूपम दृष्ट्वा. By seeing this such fierce ईदृक् घोरम form of mine. Te vyathama, let there be no distress in you. Vimudha bhavaha cha ma, and no perplexion be there in you. Vyapetabhihi pritamanaha tvam tat-eva me idam rupam punaha prapashya. Being free from fear, with fear gone away. Vyapetabhihi pritamanaha, cheerful at heart. Behold this again, that same form of mine. That same. Tat-eva. छंदो विश्लेषण. माते व्यथा मा च विमूढ़ भावो. एकादश अक्षराणि. माते व्य द्वे द्वे एका. था मा च द्वे द्वे एका. विमूढ़ एका द्वे एका. भावो द्वे द्वे मात्राः. ततज गग गणैः इंद्रवज्रावृत्तम्. दृष्ट्वा रूपं घोरमीदृङ्ममेदम्. एकादश अक्षराणि. दृष्ट्वा रु द्वे द्वे द्वे. पम घोर द्वे द्वे एका. मीदृङ्म द्वे द्वे एका. ओके. मेदम द्वे द्वे मात्राः. म त त ग ग गणैः शालिनी वृत्तम्. व्यपेतभिः प्रीतमनाः पुनस्त्वम्. एकादश अक्षराणि. व्यपेत एका द्वे एका. भीः प्रीत द्वे द्वे एका. मनाः पुः एका द्वे एका. नस्त्वं द्वे द्वे मात्राः. सो एका द्वे एका. जभान ताराज जभान. जत ज ग ग गणैः उपेन्द्रवज्रावृत्तम्. तदेव मे रूपमिदं प्रपश्य. एकादश अक्षराणि. तदेव एका द्वे एका. मे रूप द्वे द्वे एका. मिदं प्र एका द्वे एका. पश्य द्वे द्वे मात्राः. जत ज ग ग गणैः उपेन्द्रवज्रावृत्तम्. अस्मिन् एकादशाध्याये 49तमे श्लोके और 49तमे श्लोके उपजाति छंदः. स्वाध्याय, नोट्स ऑफ सेल्फ स्टडी. In the phrase tat eva me idam rupam, there are the two pronouns tat and idam, which brings to mind the shlokaha which explains when to use the pronouns etad, idam, adas, tad. Idamastu sannikrishtam samipataravarti chaitado rupam adasastu viprakrishtam taditi parokshe vijaniya. This is Aryabhrutta. Idam, this, is sannikrishtam, nearby. Maybe you can point to it. Etad, also this,
is Samipatarvarti, is still closer. Maybe you can touch it. Others, this is Viprakrishtam, non-specific, maybe of close acquaintance, but not necessarily inside. Tat, that is Parokshay, certainly out of sight. Here, Sri Krishna is back to Tat Rupam, that Rupam, which was Parokshay, out of sight. By making it Idam Rupam, this Rupam, Sannikrishtam, nearby. Sri Krishna knew very well that what form he showed was Ghoram Rupam, a form which ordinary person cannot withstand. Even devans started running helter-skelter. Bhitani rakshamsi dishah travanti, 11-36. But now, Sri Krishna is compassionate. Te vyatha ma, let there be no distress. Vimuda bhavaha cha ma, and no perplexion in you. The perplexion was evident in Arjuna saying in 11-45. Adrushta purvam društva rujta asmi. Seeing what was never seen before, I am delighted. Me manacha bhayena pravyathitam. But my mind is also agog with awe. It is such a satisfactory feeling to be able to connect with the quotes in the previous shloka. Shubhamastu.